नमो नमः श्रीमात्रे नमः। ओम खं ब्रह्म। अद्य वयं नाट्यवाङ्मयस्य अष्टाचत्वारिंशत् भागस्य मल्लिकामारुतम् इत्याख्यस्य नाटकस्य विषये आलोचनां कुर्मः। तर्हि अयान्तु विषयारम्भं करिष्यामः। मल्लिकामारुत नाटकस्य रचयिता कः? उद्दण्डकविः। मल्लिकामारुते कति अंकाः सन्ति? 10 अंकाः। मल्लिकामारुतं रूपकस्य कस्मिन् भेदे अंतर्भवति? प्रकरणे। मल्लिकामारुते रूपकस्य कः भेदः अस्ति? प्रकरणम्। मल्लिकामारुतं कस्य प्रकरणस्य अनुकरणं करोति? मालतीमाधवस्य। उद्दण्डकवेः पितुः नाम किं? रङ्गनाथः। उद्दण्डकवेः मातुः नाम किं? रङ्गदेवी। यथा उद्दण्डं रङ्गनाथ सूतमलभत यं रङ्गदेवी तथाम्बा इति। उद्दण्डकवेः अन्यनाम किं? दण्डीकविः। दण्डीकवेः पितामहस्य नाम किं? गोकुलनाथः। गोकुलनाथस्य पुत्रस्य नाम किं? श्रीकृष्णभट्टः। श्रीकृष्णभट्टस्य पुत्रस्य नाम किं? रङ्गनाथः। दण्डिनः अन्यनाम किं? इदुगूपनाथः। केनाज्ञया मल्लिकामारुतं प्रकरणम् उद्दण्डकविः रचयामास? विक्रमाज्ञया इत्युक्ते विक्रमस्य आदेशानुसारेण। विक्रमः कस्य नगरस्य शासकः आसीत्? ताम्रचूडक्रीडनगरस्य। बिल्हण विज्ञानेश्वरादयः कस्य राज्ञः राजसभायां सभापण्डिताः आसन्? कल्याणनरेश त्रिभुवन मल्लस्य। संशयातिशयालङ्कारस्य उदाहरण प्रसंगे काव्यादर्शे दण्डी किम् अवोचत्? स्तनयो जघनस्यापि मध्ये मध्यं प्रिये तव अस्ति नास्तीति संदेहो न मेत्यापि निवर्तते। उद्दण्डकविः ताम्रचूडक्रीडनगरस्य कं राजानं स्मरति? विक्रमम्। मल्लिकामारुतप्रकरणे कः विषयाः वर्णिताः? विश्वावसुनन्दिन्याः मल्लिकायाः कुन्तलेश्वरमात्यस्य ब्रह्मदत्तस्य पुत्रेण मारुतेन सह प्रणयप्रसङ्गाः वर्णिताः। अप्रचलितशब्दानां प्रयोगाः कस्मिन् प्रकरणे समभूत्? मल्लिकामारुते। मल्लिकामारुतप्रकरणे अङ्गीरसः कः? शृङ्गाररसः। मल्लिकामारुते प्रकरणे नायकः कः? मारुतः। मल्लिकामारुतप्रकरणे नायिका का? मल्लिका। अद्य एतावत् पर्यन्तम् 48 भागस्य विषये वयम् आलोचनां कृतवन्तः। श्वः 49 भागस्य विषये आलोचनां विधास्यामः। अतः सर्वेभ्यः धन्यवादाः। नमो नमः।